अथ गणेशगकार अष्टोत्तरशतनामावली गकाररूपो गम्भीजो गणेशो गणवन्दितः गणनीयो गणो गण्यो गणनातीतसद्गुणः गगनादिकसृद्गङ्गासुतो गङ्गासुतार्चितः गङ्गाधरप्रीतिकरो गवीषेड्यो गदापहः गदाधरनुतो गद्यपद्यात्मककवित्वदः गजास्यो गजलक्ष्मीवान् गजवाजीरतप्रदः गञ्जानिरतशिक्षाकृद् गणितज्ञो गणोत्तमः गण्डदानां चितो गन्ता गण्डोपलसमाकृतिः गगनव्यापको गम्यो गमनादिविवर्जितः गण्डदोषहरो गण्ड भ्रमद्भ्रमरकुण्डलः गतागतज्ञो गतिरो गतमृत्युः गतोद्भवः गन्धप्रियो गन्धवाहो गन्धसिन्धूरबृन्दगः गन्धादिपूजितो गव्य भोक्ता गर्गादिसन्नुतः गरिष्ठो गर हरो गरलीभूषणः गविष्टो गर्जिता रावो गभीरहृदयो गदी गलत्कुष्ठहरो गर्भप्रदो गर्भभ्रक्षकः गर्भाधारो गर्भवासी शिशुज्ञानप्रदायकः गुरुत् गरुडध्वजवन्दितः गयेडितो फलदश्च गयाकृतिः गदाधरावतारी च गन्धर्वनगरार्चितः गन्धर्वगानसन्तुष्टो गरुडाग्रजवन्दितः गणरात्रसमाराध्यो गर्हणस्तुतिसाम्यधिः गर्तादि गर्ताभनाभिः गव्योतिः दीर्घतुण्डोघभस्तिमान् गर्हिताचारदूरश्च गरुडो फलभूषितः गजारीविक्रमो गन्धर्वमोषवाजी गतश्रमः गवेषणीयोगमनो गहनस्तमुनिस्तुतः गव्यच्छिद् गण्डकभिद् गह्यरापथवारणः गजदन्तायुधो गर्जद्रिपुघ्नो गजकर्णकः गर्ज गजचर्माय गणाध्यक्षो गणार्जितः गणिकानर्तनप्रीतो गच्छन् गन्धफलिप्रियः गन्धकादिरसाधीशो गणकानन्ददायकः गरभादिजनुर्हर्ता गण्डकीगाननोत्सुकः गण्डूषिकृतवाराशिः गरिमालघिमादिदः गवाक्षवत्सौधवासी गर्भितो गर्भणीसुतः गन्धमादनशैलाभो गण्डभेरुण्ढविक्रमः गदितो गद्गदाराव संस्तुतो गौहरीपतिः गजेशाय गरीयसे गद्येढ्यो गतभिः गदितागमः गर्हणीयगुणाभावो गङ्गाधिकशुचिप्रदः गणनातीतविद्याश्रीबलायुष्यादिदायकः एवं श्रीगणनाथस्य नाम्नाम् अष्टोत्तरं शतं पठनात् श्रवणात् पुंसां श्रेयः प्रेयः प्रदायकं पूजान्तेयः पठे नित्यं प्रीतः सन्तस्य विघ्नराड् यं यं कामयते कामं तं तं शीघ्रं प्रयच्छति दुर्वयाभ्यर्चयन्देवम् एकविंशतिवासरन् एकविंशतिवारं यो नित्यं स्तोत्रं पठेद्यदि तस्य प्रसन्नो विघ्नेशः सर्वान् कामान् प्रयच्छति इति श्रीगणेशगकार अष्टोत्तरशतनामस्तोत्रं सम्पूर्णम्